श्रीगुरुभ्यो नमः ॐ श्रीमात्रे नमः हरिः ॐ अथ श्रीवाराही द्वादशनामस्तोत्रम् श्रीहयग्रीव उवाच शृणुद्वादशनामानि तस्या देव्या घटोद्भव यदा कर्णनमात्रेण प्रसन्ना सा भविष्यति पञ्चमी दण्डनाथा च सङ्केता समयेश्वरी तथा समयसङ्केता वाराही पौत्रिणी शिवा वार्ताली च महासेनाप्याज्ञा चक्रेश्वरी तथा अरिघ्नी चेति सम्प्रोक्तं नामद्वादशकं मुने नामद्वादशकाभिख्य वज्रपञ्चरमध्यगः संकटे दुःख न कदाचन मानवः एतैर्नामभिरप्रस्था संकेता बहुतुष्टुहु तेषां अनुग्रहार्थाय प्रचचालचसा पुनः इति श्रीब्रह्मांडपुराणे श्रीललितोपाख्याने सप्तदशोध्याये श्रीवाराही द्वादशनामस्तोत्रम् हरिः ॐ तत्सत्